सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा येनाक्षरसमाम्नायं अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोस्मि मुनित्रयम्। नमस्कारः। श्रूयते वा? किञ्चित् कर्तरि भविष्यति, अद्य जालपुटस्य सम्पर्कः अत्र दृढः नास्ति। इदानीं सम्यक् अस्ति इति मन्ये। इदानीं सम्यक् अस्ति वा? अस्तु, तर्हि गतसप्ताहे क्तप्रत्ययस्य अध्ययनं कृतवन्तः। क्तप्रत्ययः कुतः आगच्छति, किमर्थं वयं कथं कदा प्रयुञ्ज्महे क्तप्रत्ययस्य प्रयोजनं? कर्मणि प्रयोगे, कर्मणि प्रयोगे, भूतकालविषये, भूतकालविषये कर्मणि मध्ये। यथा वयं तव तु कर्तरि स्थाने कर्मणि प्रयोगे, हा तत्र यदा खादितवान् अस्ति चेत् वान् इति तक्तव्यः, वान् इति अनन्तरं किं यत् किमपि रूपं सिद्ध्यति तत् खादितः इति रूपं, खादितं, खादितः, खादिता, प्रायशः सर्वत्र तथा भवति इति नास्ति, परञ्च प्रायशः नाम बहुत्रशः तथैव भवति। हा तर्हि यदा कर्मणि रूप कर्मणि प्रयोगे लङ्लकारस्य प्रयोगम् अपि वयं पठितवन्तः खलु, बालेन पाठः अपठ्यत, बालेन पाठः अपठ्यत, बालेन पाठः पठितः, बालेन पाठः पठितः। तर्हि अस्माकं समीपे विकल्पः विकल्पद्वयम् अस्ति, यथा कर्मणि लङ्लकारस्य प्रयोगं कुर्मः वा कृतप्रत्ययस्य प्रयोगं कुर्मः। सत्यं वा? द्वयोपि समानार्थ, समानार्थ एव। यथा अहं, यथा बालकः पाठः, बालकः पाठम् अपठत् कर्तरिप्रयोगे, बालकः पाठम् अपठत्, बालकः पाठं पठितवान्, समानमस्ति खलु? तथैव कर्मणि मध्ये बालेन पाठः अपठ्यत, बालेन पाठः पठितः, समानमस्ति। गतसप्ताहे कानि कार्याणि कृतवन्तः वयं सर्वे, नाम अस्माभिः कानि कार्याणि कृतानि क्तप्रत्ययस्य प्रयोगं कृत्वा, कानिचन वाक्यानि कृपया वदन्तु सर्वे। आरम्भः को करोति? स्वप्ना महोदय। मया मया आपणः गता, नो आपणः गतः, मया आपणः गतः, अनन्तरं मया उद्यानं सस्यानि, प्लांट, व्हाट डू आई से, प्लांट आरोपितानि, आरोपितानि सस्यानि, आरोपितानि, नो सस्यानि खलु,
सस्यानि आरोपितानि मया आपणतः किमपि उक्तवती उद्याने मया उद्याने सस्यानि मया उद्याने सस्यानि आरोपितानि उत्तमं सरस्वती नास्ति महोदय तृतीय क्रमांक कस्य अस्ति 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 क्षम्यतां क्षम्यतां वदतु महोदय बालकेन विद्यालयः गच्छतः बालकेन विद्यालयः गच्छतः योग्यमस्ति वा त प्रत्ययः अस्ति गतवान् त प्रत्ययः कथं सिद्ध्यति गतवान् तत्र वान् इति निष्कासयति गतः गतः गता गतम् बालकेन विद्यालयः गतः बालकेन पाठशाला गता बालकेन पाठशाला गता भवत्या कानि कार्याणि कृतानि भवत्या कानि कार्याणि कृतानि गतसप्ताहे मया कार्यालये कार्यं कृतं मया कार्यालये कार्यं कृतं गृहे पाकं कृतं अनन्तरं संस्कृत अभ्यासः कृतः वा अस्तु संस्कृत अभ्यासः कृतः उत्तमं अग्रे कस्य क्रमः अस्ति तृतीयः क्रमः कस्य अस्ति अत्र न दृश्यते सुकन्या जयन्ती तृतीयः इन्दिरा महोदय अस्ति सा तु अद्य नास्ति जयन्ती महोदय भवती स्वीकरोतु अग्रिम गतसप्ताहे मया कोऽपि कार्यं न कृतवती मया कोऽपि कार्यं न कृतम् न कृतम् आवाभ्यां मिल्वाकी नगरे मिल्वाकी नगरं तत्र विवाहम् एव भवतः विवाहेन आवाभ्यां आवाभ्यां अहं विवाहं कृतः विवाहेन कार्यक्रमे भागः गृहीतः अग्रे गृहीतः बृहत् कठिन वातावरण तः अपि विवाहं कृतवन्तः उत्तमम् अस्तु
राममूर्ति महोदय भवान करोतु प्रयत्न धन्यवाद धन्यवाद महोदय भवता कानि कार्याणि कृतानि भवता कुत्र गतम भवता कुत्र गतम आवाभ्याम मिल्वाकी नगरम आवाभ्याम मैडिसन नगरतः पर्यन्तं मिल्वाकी नगरम वर्गस्य गतसप्ताहस्य चलचित्रं दृष्टं वा भवता चलचित्रं वीडियो वीडियो कक्षायाः न न महोदय कार्यालय कार्य कार्य कार्यावस्था अहं कृतम् अस्तु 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 चिन्ता नास्ति हा अस्तु महोदय धन्यवादः अग्रे कस्य क्रमः अस्ति पञ्चमः हा अनिल महोदय वदतु कृपया वदतु गतसप्ताहे मया परिपथं निर्मितं परिपथम् इत्युक्ते किं सर्किट् सर्किट् परिपथं निर्मितम् उत्तमं परिपथं निर्मितं कुत्र निर्मितं परिपथं परिपथं कार्यालये गृहकार्यालये निर्मितम् उत्तमं गृहकार्यालये परिपथं निर्मितं सुन्दरम् अग्रे अनन्तरं किं कृतं गतसप्ताहे त्रीणि चत्वारि दिवसः चिकित्सालयः गतः गतः उत्तमं अनेकानि मया अनेकानि मया आपणात् अनेकानि तन्तुः कृतः उत्तमं तन्तुः कृतः तत्पर्यन्तं व्हाट यू कॉल टेस्ट प्रयोगः तत्पर्यन्तं तन्तु तन्तौ तन्तु षष्ठी विभक्ति तन्तोः प्रयोगः कृतः प्रयोगः कृतः कुत्र कृतः प्रयोगः परिपथे कृतः वा परिपथे कृतः तन्तोः मूलं किमस्ति नाम धातुः अस्ति किमस्ति धातु मेटल् आयरन् व्हाट डू कॉल आयरन् आसः ओ एवं सीरियल केबल् तत्र विद्युत् प्रवाहः अपि अस्ति वा विद्युत् पञ्च वोल्ट् प्रवाह इति अस्ति वा ओ एवं उत्तम अत्र परिपथस्य उपयोगः कुत्र भवति परिपथ ट्रेनिङ्ग् प्रशिक्षणे अस्ति वा प्रशिक्षणे लिनक्स् प्रशिक्षणे छात्रा उपयोगं ओ एवं वा उत्तमम् उत्तमं महोदय तन्तुः इत्युक्ते किं
तंतु केबल इत्युक्ते वायर केबल केबल वायर धन्यवाद एकः प्रश्नः अस्ति महोदय अतरी प्रयोगः बालकः माम दृष्टवान ओके कर्मणि प्रयोगः हाउ टू से दैट कथम आई विल ट्राई ओके बालकः माम दृष्टवान सो बालकेन अहम् दृष्टः अहम् दृष्टः यू विल से अहम् दृष्टः इट इज लाइक दिस बालकेन अहम् दृष्टवान् अपश्यत् न कर्मणि प्रयोगे लङ्लकारे किम् अस्ति रूपम् अदृश्यत अदृश्यत अदृश्यताम् अदृश्यन्त अनन्तरम् अदृश्ये बालकेन अहम् अदृश्ये बालकेन अहम् अदृश्ये इति भवति यदा क्त प्रत्ययः अस्ति चेत् बालकेन अहम् दृष्टः वा यदा यदा स्वप्ना महोदय वदति चेत् बालकेन अहम् दृष्टा इति दृष्टः अग्रे कस्य क्रमः अस्ति कार्तिक महोदय भवान् वदतु मया गतसप्ताहे आम्लजनकस्य कृते कान्सन्ट्रेटर्स् विषये संशोधनं कृतम् उत्तमं तेन किं निष्पन्नं भवति संशोधनात् परं इदानीमपि साफल्यं न प्राप्तं साफल्यं न प्राप्तं मया उत्तमं अनन्तरं जियोलाइट्स बहु कष्टं प्राप्तं कष्टं भविष्यति जियोलाइट्स इति वस्तूनि न प्राप्तानि नाम तत्र कष्टकरं भवति अहं जानामि अग्रे अग्रे बहु प्रयत्नं कृतं कोऽपि भारतदेशे कोऽपि न दत्तं बहवः बहिः देशात् इम्पोर्ट् किमस्ति इम्पोर्ट् आयात् इति अस्ति आयातं बहु रूप्यकाणि इच्छितानि ते षोडशलक्षाणि रूप्यकाणि प्रति टन् ओ एवं वा सामान्यतया मूल्यं किम् अस्ति जियोलाइट्स इति वस्तुनः त्रयायुतः 30,000 पर टन् एवं षड्लक्ष इदानीं 600 अस्ति वा प्रति किलो अनन्तरं किं कृतम् अत्र एव निर्माणं कर्तुं शक्तुम् कस्य मूल्यः लिथियम् जियोलाइट ओ लिथियम् जियोलाइट अस्तु उत्तमम् बहु अस्तु उत्तमम् अग्रे कस्य क्रमः अस्ति प्रिया महोदय मया सङ्गणकः स्थगितः सङ्गणकः स्थगितः उत्तमं न चलितः सम्यक् न चलितः उत्तमम् अग्रे सङ्गणकः अपि अस्ति द्वयोः नाम पुल्लिङ्गे अपि अस्ति नपुंसकलिङ्गे अग्रे वदतु गतवारे मया प्रतिदिनं मातापिता दूरवाण्या उक्ता सम्यक् वा
माता पितरौ माता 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 पितृभ्यां सह वार्तां कृता वार्ता कृता वा चर्चा कृता इफ आई वांट टू यूज आई स्पोक और आई कॉल्ड हां मया हां मया उक्ता मया उक्तम मया कया सह वा काभ्यां सह उक्तम मया माता पितरौ माता पितृभ्यां सह हाँ माता पितृभ्यां सह उक्तम अग्रे तदनंतरम मया भारत देशे कोरोना स्थिति दृष्ट्वा किंचित रुदिता रुदिता मया रुदितम मया भारत देशे कोरोना कोरोना स्थितिम दृष्ट्वा रुदितम तत्र कर्मपदं नास्ति खलु मया कदा रुदितं मया स्थितिं दृष्ट्वा रुदितं अग्रे मया अपि पाकः पक्वः मया बहूनि कार्याः कृताः कार्याणि कृतानि कार्याणि कृतानि मया माता पितरौ उक्ता हस्तौ प्रक्षाल्या स्मरिता डज दैट मेक सेंस या काइंड ऑफ हस्त प्रक्षालनं करोतु इति मया उक्तम् एवं माता पितरौ आई रिमाइंडेड देम हां स्मरितवती हां त स्मारितव्यम् मया स्मारितव्यम् स्मारितम् इज टू शुड बी रिमाइंडेड मया स्मारिता मया स्मारितम् मया स्मारितम् सॉरी मया स्मारितम् अवगच्छति वा स्मारितम् अस्तु स्मारितवती अहं स्मारितवती मया स्मारितम् उत्तमम् अग्रे कस्य क्रमः अस्ति अष्टम अस्तु राजश्री महोदय नमस्ते महोदय नमस्कारः गतसप्ताहे मया नगरे लॉकडाउन आरब्धम कुतः पठति महोदय नहीं लिखित भवत्या लिखितम वा ना व्हेन द अदर्स वर टॉकिंग आई वाज ट्राइंग टू राइट सेंटेंस ओके ओके अस्तु तरी मा लिखतु हां अधुना तथैव वदतु हां अच्छा मा एन अभ्यास अपि भवति संभाषणस्य हां वदतु गत सप्ताहे मया नगरे लॉकडाउन गमनागमन रोधः आरब्धम इट स्टार्टेड गमनागमन रोधः आरब्धः आरब्धः गमनागमन गमनागमन रोधः आरब्धः गमनागमन रोधः आरब्धः अतः मया बहिः न गन्तम् मया बहिः न गतम न गतम मया न गतम मया न गतम गृहे एव स्थितम गृहे एव स्थितम हां उत्तमम अग्रे मया सख्या सह भ्रमणं कृतम गृहे एव भ्रमणं कृता गृहे एव भ्रमणं कृतं वा बहिः गत्वा भ्रमणं कृतम् अन्तर्जालस्य मध्ये बहिः भ्रमणं अस्तु अस्तु अनन्तरम् अस्तु धन्यवादः इतोपि किमपि अस्ति वा वदतु गृहे पक्त्वा न गृहे पक्तम्
गृहे भोजनानि पक्तानि गृहे भोजनं पक्तम् उत्तमम् उत्तमम् अग्रे अग्रे कस्य इति पक्ता किमर्थं मया मया पक्ता मया भोजनः पक् भोजन मया भोजनं पक्तम् मया रोटिका पक्ता मया सूपः पक्तः इति भवति अग्रे कस्य क्रमः अस्ति नवम नमस्ते महोदय गीता महोदय वदतु महोदय गत शनिवासरे मया प्रवेशपरीक्षा लिखिता अनन्तरम् अनन्तरं मया आपणाः गतः बहूनि गृहकार्याणि कृतानि उत्तमम् अनन्तरम् संस्कृत अभ्यासः कृतः अहं परीक्षा सिद्धताम् एव कृतवती लताकक्षातः गृहपाठः न कृतः मया न कृतः नूतनाः नूतना कथा पठिता वा कापि न महोदय न पठिता अनन्तरं किमपि संस्कृतस्य लेखः पठितः वा भवत्या न पठिता अस्तु न महोदय न आई मीन ओन्ली केवलं प्रवेशपुस्तके एवं वा परीक्षा कथम् आसीत् परीक्षा अन्म्यूट् कृत्वा वदतु गीता महोदय परीक्षा कथं सम्यक् लिखितवती महोदय सम्यक् लिखिता परीक्षा लिखिता उत्तमं बहु उत्तमं अस्माकं लिखितम् अस्ति लिखितवती परीक्षा लिखिता मया परीक्षा लिखिता परीक्षापत्रिका तु भिन्नः भवति अत्र अहं तु संस्कृतभारत्याः भारतदेशस्य प्रश्नपत्रिका अभ्यासं कृतवती अत्र किञ्चित् भिन्न परीक्षापत्रिका भवति एवं वा तर्हि अत्र मोस्ट् आफ् द थिङ्ग्स् अस्माभिः संस्कृतेन लिखितव्यं मोस्ट् आफ् द स्टफ् इन् संस्कृतम् ओन्लि जस्ट् ओन्लि वन् आर् टू क्वशन्स् इन् इन् लैक् ऐ चोस् टु रैट् इन् कन्नड if somebody chooses to write in English, they can write it in English. I wrote in Kannada. Tari tatratya pariksha patrika sarala asti va kathina asti? Kathina asti. Bharata Deshasya Prashna patrika yaha apekshaya एषा प्रश्नपत्रिका कठिना अस्ति अण्ड् द साम्पल् पेपर्स् अपि न अवैलबल् महोदय अस्तु उत्तमं तर्हि तर्हि फलितं कदा प्राप्स्यति जून् मासस्य अन्तिमसप्ताहे प्रायशः अस्तु अस्तु उत्तमम् अस्मान् सूचयतु कृपया अण्ड् पासिङ्ग् इस् 70% महोदय पासिङ्ग् पर्सेण्टेज् इट्सेल्फ् इस् 70 अस्तु अत्र
तर्हि तत्र उत्तीर्णः स्तरः सप्ततिप्रतिशतं वा अङ्कानां प्राप्तुं अस्तु उत्तमं अग्रे पत्रान् दास्यति वा एकवारं जुलै मासे लिखिष्यामि का परीक्षा परेश गीता महोदय शक्यमस्ति चेत् साहाय्यं करोतु महोदयस्य Mohodaya, that is what I'm telling. What do you call? Atratha Prashnapatrika na available, Mohodaya. Sample eva na available. Na bhavatya patrika dasyati va. Whatever question Mohodaya, it's not possible. Vayam Zoom meeting madhe te preshitavantaha prashna patrikam samaya bhavati chet we have to submit. Then prashna patrika goes. No hard copy or no copy for us, Mohodaya. Oh. That is what, if we want to practice, we have to take the India paper and practice. But atra to bhinna bhavati, atra reference to context na asti in prashna patrika and most of the stuff, it is different. Astu, Mohodaya. Dhanyavad. Agre kasya krama asti aduna? Rajashri Mohodaya asti va? Na, Rajashri Mohodaya jata. अनन्तरं सुकन्या महोदय जया महोदय जय भवत्याः क्रमाङ्कः द्वादश तस्मात् पूर्वं सुकन्या महोदय भवती वदतु दश क्रमाङ्कः गतसप्ताहे मया सम्भाषणसन्देशपत्रिकायाः काश्चन कथाः पठिताः उत्तमम् अनन्तरम् अनन्तरं संस्कृतपाठः पाठितः अपि संस्कृतं पाठः पाठितः उत्तमम् अनन्तरं जनन्या सह भाषणं कृतम् उत्तमम् अनन्तरं कार्यालयस्य गृहस्य च कार्यं कृतम् उत्तमम् अनन्तरं पेषणयन्त्रं चालितम् अनन्तरं पुत्र्या सह ग्रन्थालयः गतः उत्तमम् अनन्तरं मम मातुलस्य पुत्रस्य गृहं कुटुम्बेन सह रात्रिभोजनार्थं गतम् उत्तमं तत्र गमनागमनरोधः नास्ति वा किं कोरोना नास्ति महोदय अत्र ओ ओ भवती भारतदेशे नास्ति खलु अस्तु न महोदय आस्ट्रेलिया देशे वसामि कोरोना नास्ति उत्तमं नास्ति महोदय सुन्दरम् अत्रापि कोरोना नास्ति महोदय यूएसए मध्ये नास्ति वा अमेरिका देशे नास्ति महोदय बैडन् उक्तवान् मुखकवचं विना भ्रमणं शक्यम् इति ओ उत्तमं जया महोदय भवती अधुना भवत्याः क्रमः अस्ति कृपया वदतु नमस्कार प्रथम मया संस्कृत गृहपाठः कृतः उत्तमं मित्रेण सह अहं तं गृहं गतम् अस्तु अहं मया इन फर्स्ट पर्सन अहं गतम् इज आल्सो ओके बिकॉज़ इट इज गत्यर्थक सो अहं गतम् इज आल्सो ओके अग्रे गतम् मया बहवः गृहकार्याणि कृतानि बहूनि गृहकार्याणि कृतानि
अग्रे मया बहवः गृहकार्याणि कृतानि कृतानि हां शुड आई से बहुनि आर बहवः हां इफ कार्याणि इज नपुंसक लिंगे सो इट विल बी बहुनि विचाराः कृता बहवः विचाराः बहूनि कार्याणि कृताः मया वार्ता बहूनि वार्ता श्रुता बहवः वार्ता स्त्रीलिङ्ग मया बहिः गत्वा I went for a walk basically that's what I want to say maya bahi chalitva bahu anandam anubhavah anubhavatah anandah anubhutah anandah anubhutah anandah anubhutah uttamam anubhutah ha kim mohode uktavan anil mohode बहुन वार्ताः बहुनि वार्ताः वार्ता स्त्रीलिङ्गे अस्ति खलु तर्हि तत्र भवि भव्यः परञ्च तत्र किञ्चित् कष्टकरम् अस्ति अत्र नैकाः वार्ताः श्रुताः इति सरलम् अस्ति नैकाः वार्ताः श्रुताः उत्तमम् महोदय वाक्यं सम्यक् वा अमेरिका देशे कोरोना कीटाणुना मृत्यु प्राप्तम् कोरोना कोरोना कीटाणुः उकारान्त स्त्रीलिङ्ग शब्द पुल्लिङ्ग शब्द कोरोना कीटाणुः मृत्युः प्राप्तम् प्राप्तम् मृत्युः प्राप्तः मृत्युः नपुंसकलिङ्गे अस्ति मृत्युः प्राप्तम् मृत्युः प्राप्तम् तथा भवति अस्तु अधुना किं कृतवान् अधुना मम कापि सिद्धता नास्ति नाम पाठ्य अधुना कानिचन अंशा नाम केचन अंशाः अधुना अवशिष्टाः यथा कर्मणि लोट् लकारः अनन्तरम् अस्ति यणसन्धिजातः गुणसन्धिजातः यान्तावान्तादेशः अनन्तरं पररूपसन्धिः विसर्गसन्धिः अस्ति वा अहं न जानामि चत्वारः पञ्च अंशाः एव अवशिष्टाः अनन्तरं कथा अस्ति नाम अस्माकं परीक्षा कदा भविष्यति कोऽपि जानाति वा परिचयपरीक्षा सेप्टेम्बर् मासे भविष्यति खलु जनवरी मध्ये जनवरी तो बहु समय अस्ति अस्माकं समीपे अधुना तु विल डू लॉट ऑफ रिवीजन विल डू क्वेश्चन पेपर रिवीजन तदनन्तरं कथा अपि अस्ति कथा अपि अवशिष्टा अनन्तरं व्यवहारिक शब्दाः अपि अवशिष्टाः अनन्तरं किम् अस्ति पुस्तके पदसङ्ग्रहः अस्ति महोदय अत्र कानिचन पदानि सन्ति वाक्यनिर्माणं करणीयम् अन्वयरचना महोदय अन्वयरचना अपि अवशिष्टा अन्वयरचना सुभाषितानि अपि अवशिष्टा चाटुश्लोकः समस्या अपि अस्ति अस्तु तर्हि सर्वं करणीयम् अस्माभिः अस्तु तर्हि करिष्यामः चिन्ता नास्ति अधुना सम्भाषणस्य किमपि अभ्यासं कुर्मः वा संस्कृतसम्भाषणस्य किञ्चित् व्याकरणं त्यक्त्वा सम्भाषणस्य अभ्यासं कुर्मः खलु वा न वा किं चिन्तयन्ति सर्वे आं वा
तरी अशु अशु अशुभाषणम् इति स्वीकुर्मः वा अशुभाषणम् अहम् एकं विषयं दास्यामि क्षम्यताम् एकं विषयं दास्यामि भवन्तः अनुक्षणं किमपि वदतु विषयम् अनुसृत्य नाम पञ्चवाक्यानि दशवाक्यानि इति अङ्गीकुर्वन्ति वा सर्वे डु यू आल् एक्सेप्ट् प्रयत्नं प्रयत्नं तु सर्वे सदा सदैव स्वप्ना महोदय अधिकं हसति किमपि किमर्थं महोदय भवत्याः क्रमः प्रथमः अतः वा अस्तु सरलः विषयः नाम सरलं विषयं दास्यामः चिन्ता दास्यामि भवती का विषय स्वीकरोति गृहं गृहमिति विषयं स्वीकृत्य वदतु गृहं सरलं विषयमस्ति कर्मणि प्रयोगे न कस्मिन्नपि प्रयोगे चिन्ता नास्ति यथाचित् मम गृहे मम न अहं मम मम गृहस्य पुरतः एका शिक्षिका वसति मम मम गृहे मम पति मम पुत्रः च वसतः मम गृहे पृष्ठतः त्रीणि वृक्षाः सन्ति त्रीणि इस् नाट् करेक्ट् त्रयः वृक्षाः सन्ति मम गृहे द्वौ सङ्गणके सः गृहं कुत्र अस्ति न जानीमः खलु गृहं ओके मम गृहम् अमेरिकादेशे अस्ति अयत्र कुत्र मम गृहं अमेरिकादेशे टेक्सस् राज्ये ह्यूस्टन् नगरे अस्ति अस्ति उत्तमम् इति प्रथमं वाक्यं वक्तव्यम् अनन्तरं सर्वं अस्तु चिन्ता नास्ति उत्तमं अग्रे कस्य क्रमः अस्ति द्वितीयः सरस्वती महोदय भवती पुस्तकं पुस्तकम् इति विषयं स्वीकृत्य वदतु पुस्तकं वदतु पञ्चवाक्यानि सप्तवाक्यानि पर्याप्तानि मम गृहे बहूनि पुस्तकानि सन्ति संस्कृतपुस्तकम् आङ्ग्लभाषस्य पुस्तकम् अपि अस्ति सन्ति अहं पुस्तकं पठनं बहु इच्छामि पुस्तकस्य पठनं बहु इच्छामि प्रतिदिनम् अहं दशमं पेजस् पृष्ठाः पठामि पृष्ठान् पठामि
पृष्ठान् पठामि. मम कार्यालयं कार्यालये अपि बहूनि पुस्तकानि पठनम् आवश्यकं भवति. I mean, it's necessary to read a lot of books. मम पूजागृहे अपि श्लोकाः पुस्तकानि सन्ति. श्लोकपुस्तकानि सन्ति. श्लोकपुस्तकानि श्लोकानां पुस्तकं श्लोकपुस्तकं श्लोकं श्लोकपुस्तकानि सन्ति. पुस्तकस्य विषये किमपि वदतु. अस्मात् ज्ञानं ददातु. किमपि वदतु. पुस्तकं किं करोति. पुस्तकं पठनाय पठनेन अहं ज्ञानं सन्तोषं प्राप्नोमि. अहं मम पुत्र्यै पठनं शिक्षणम् अपि शक्नोमि पुस्तकं पठनाय. पठनेन ऐम् एबल् टु टीच् हर् टु. या या गुड् ओके उत्तमम् अस्तु पर्याप्तं महोदय धन्यवादः. उत्तमम् अग्रे कस्य चतुर्थः जया महोदय अस्तु. जयन्ती क्षम्यतां जयन्ती महोदय भवती विषयं स्वीकरोतु. संस्कृतं संस्कृतं पठनार्थं आवश्यकं प्रति भारतीयजनानि इति अहं चिन्तयामि. संस्कृतं सर्वं वदति गुरुजना वदति तत् देवभाष्यम् इति. संस्कृतं पठनाय सर्वं ज्ञानं आगच्छति. शान्ति एव भवति. किमर्थम् इति चेत् सर्व पुराण वेदज्ञानम् आगच्छति. सुभाषितानि एव द्विवाक्यम् अस्ति परन्तु सम्यक् विचारणम् एव ददाति. अहं संस्कृतम् अष्टमकक्षायां पठितवती परन्तु बहुकालं न पठामि. इत्युक्ते इच्छा एव भवति परन्तु अहं स्वदृढं न अस्ति इति कारणात् सङ्कोचम् एव अस्ति. अस्तु पर्याप्तं धन्यवादः. उत्तमं राममूर्ति महोदय भवान् स्वीकरोतु. मम देशः देशः भारतदेशः. भारतदेशः श्रेष्ठः. भारतदेशः
अहम चिन्तयामि कर्मभूमि भारत देशे बहुनि महा पुरुषः पुरुषः अभवन् अभवन् रमण महर्षि च रामकृष्ण परमहंस कांची परमाचार्य महान पुरुषः अभवन् अहम् प्रतिदिनं सरस्वती महोदये पूर्वम् उक्तं पुस्तकं विषये प्रतिदिनं रात्रि काले अहम् एक पुस्तकं स्वीकृत्य उपदेश वाक्यानि प्रतिदिनं पठितं एंड अहं विचारणं कृत्वा यत्किमपि प्रतिदिनं आचरणं किमर् कथं आचरणं करणीयं किञ्चित् अपि तस्मात् कारणात् जीवनं किञ्चित् शापल्यं प्राप्तं भवतं भवतम् अस्तु पर्याप्तं धन्यवादः सुन्दरं सुन्दरं अग्रे अनिल् कुमार् महोदय भवतः विषयः अस्ति सर्किट् खलु परिपथं भवतः विषयः अस्ति विज्ञानं संस्कृते विज्ञानम् इति विषयं स्वीकरोतु संस्कृते विज्ञानं संस्कृते विज्ञानं यदा किञ्चित् जानाति चेत् वदतु न जानाति चेत् विज्ञानम् इति स्वीकृत्य चिन्ता नास्ति विज्ञानं नपुंसकलिङ्ग एव शब्दः अस्ति शब्दम् अस्ति संस्कृत विज्ञानं अति प्राचीन एव विषय अस्ति न तु आधुनिक एव भारतदेशे विज्ञानस्य विषये संस्कृतभाषाया अपि अनेक ग्रन्थाः सन्ति रसायनिकविज्ञानः अपि अनेकाः ग्रन्थाः अस्ति रसायन चिकित्सा विज्ञानम् अपि अस्ति सुश्रुतमहर्षि पुस्तकानि अस्ति गणित विषये ज्योतिषशास्त्रविषये आर्यभट्ट पुस्तकानि सन्ति गणितविषये भास्कराचार्य लीलावती ग्रन्थ भास्कराचार्य पुस्तक नाम लीलावती न स्मृत लीलावती अस्ति संस्कृते विज्ञानस्य अनेकानि प्रमाणानि सन्ति मन्दिरे
मन्दिरे भवन मन्दिराणि भवनानि प्रसादानि आदि किं निर्मितानि च च निर्मितानि चिन्तयामि उत्तरम् एव प्राचीनविज्ञानस्य अस्ति न तु एनि मेजिक् But I am trying to say, matlab, if you see all these architectures, we'll figure out that it is all because of the science of India, not because of any magic or something. Vastu vigyana. Vastu shastra. Vastu shastra. Uttam. Vastu. Paryaptam. Chinda. Uttamam kurtam. Dhanyavad. Agrima. Karthik Mahode. Karthik Mahode. भवान् कः विषय विषयं स्वीकर्तुम् इच्छति मन्दिरम् इति स्वीकरोतु मन्दिरं मन्दिरम् अस्तु मन्दिरं देवस्य आलयम् इति अस्माकं देशे उक्तवन्तः तत्र देवः अर्थात् किं देवः अस्माकं एकशिलाखण्डः एव नास्ति तस्य प्राणप्रतिष्ठापनन्तरं तस्य आलयस्य नाम मन्दिरं यत्र सः वसति तत्र आलयस्य नाम मन्दिरं भविष्यति अन्यपन्थायाः कृते अन्यपन्थायाः अस्माकं भक्तविषयात् किञ्चित् भिन्नः भविष्यति अत्र देवस्य आलये शक्तिस्वरूप शक्तिपुरुषसंयोगः भविष्यति तत्र शक्त्योपरि देवस्य स्थापनं भविष्यति एतद्विषये यतः अनिल् महोदयः उक्तवान् वास्तुशास्त्रं बहु सम्यक् अपि तु आवश्यकं च भविष्यति अत्र वास्तुशास्त्रं नास्ति चेत् कोऽपि मन्दिरं निर्माणं न भवितुम् अर्हति इति बहु आवश्यकम् किञ्चित् किमर्थं तत्र मन्दिरात् शक्तिः बहिः आगन्तुम् इति अस्माकं शास्त्रे उक्तवन्तः तदर्थं मन्दिरम् एक शक्तिस्थानम् एव तत्र यदि वयं अस्माकं किञ्चिदपि याच्यते अथवा याच्यन्ते अथवा प्राप्तुमिच्छन्ते तत्र प्रार्थनां कर्तुं शक्यते प्रार्थनां कर्तुं शक्यते शक्ति ददाति इति अस्माकं शास्त्राणि वदन्ति सर्वाणि शास्त्राणि वदन्ति उत्तमं उत्तमं तत्र किमस्ति महोदय यदा लघुवाक्यं करोति चेत्
तत्र किञ्चित् सौकर्यं भवति, अनुकूल्यं भवति। यदा भवान् किञ्चित् मनसि यदा किमपि चिन्तयति अनन्तरं तस्य अनुवादं करोति अनन्तरं संस्कृतेन वदति चेत् किञ्चित् कष्टकरं भविष्यति। तर्हि यथा नाम यथाशक्ति किञ्चित् प्रयत्नं करोतु, तथैव नाम हा अनुवादस्य यदा भवति चेत् तत्र गति अपि किञ्चित् नाम शनैः भवति, अनन्तरं तेन अस्माकं धाराप्रवाहिकता अपि न भवति, नाम फ्लुएन्सि न भवति भवति, अतः किञ्चित् तथा करोतु। उत्तमं, चिन्ता नास्ति। सो व्हाट यू आर सजेस्टिंग इज वी शुड नॉट डू ट्रांसलेशन। ट्रांसलेशन करोति चेत् तत्र अस्माकं वक्तव्यस्य नाम भाषणस्य गतिः किञ्चित् वर्धिता न भवति। That is the problem, I think. That is the problem we are facing. We keep on doing translation. Doshaha bhavanti chet chinta nasti. Vadatu kimapi. Nama mandiram iti vishayam swikarotu. Saralam vishayam asti. Mandiram asmakam prerana sthanam asti. Mandire bahuni vastuni santi. Mandire ghanta asti. Mandiram paritaha apanani santi. Mandire archakaha asti. Nama laghu vakyam. मन्दिरे अर्चकः अस्ति सर्वे जानन्ति, परञ्च अस्माकम् उद्देशं किम् अस्ति, संस्कृतेन वक्तव्यं। मन्दिरे अर्चकः अस्ति, तत्र मन्दिरे नैकाः भक्ताः सन्ति, हा मन्दिरे कदाचित् उत्सवः अपि भवति, तत्र सर्वे जनाः सम्मिलिताः भवन्ति, अनन्तरं किमपि कापि क्रीडां क्रीडन्ति, हा नाम एतादृशानि वाक्यानि अस्ति चेत् सुलभं भवति, तेन अभ्यासः अपि भवति अस्माकम्। लघुवाक्यमस्ति चेत् सरलं भवति, झटिति अपि भवति, अनन्तरं किञ्चित् दीर्घं करोतु, अनन्तरं दीर्घं करोतु, तथा करोतु। प्रिया महोदय अस्ति वा? भवती स्वीकरोतु। रुग्णालयः इत्युक्ते चिकित्सालयः खलु? चिकित्सालयः इति स्वीकरोतु, चिकित्सालयः। अधुना परिस्थिति दृष्ट्वा चिकित्सालयः बहु प्रधानः अस्ति। चिकित्सालये के जनाः सन्ति, चिकित्सालये वैद्याः सन्ति, परिचारिकाः सन्ति, चिकित्सालये टेक्निशियन् अहं न जानामि, तन्त्रज्ञाः अपि सन्ति, परन्तु चिकित्सालये एकः बहु उत्तमः जनः कः, सः रुग्णः। रुग्णः चिकित्सालये आपणः आपणे जनाः वदति ग्राहकः इव अस्ति, ग्राहकः उत्तमः अस्ति, ग्राहका सिमिलरली इज नॉट तर्हि तथैव तथैव चिकित्सालये रुग्णः बहु प्रधानं भवति। चिकित्सालये चिकित्सालये चिकित्सा सर्जरी, आई एम थिंकिंग ऑफ सर्जरी, शल्यक्रिया, शल्यक्रिया चिकित्सालये शल्यक्रिया अपि भवितुम् अर्हति, भवति भवति चिकित्सालये, वैद्यः चिकित्सालये एकः सारी ऐ एम गेटिंग सो मेनी वर्ड्स आंग्लभाषायाः, परन्तु संस्कृतभाषायाः किञ्चित् कठिनमस्ति, चिन्ता नास्ति, प्रयत्नं करोतु, प्रयत्नं करोतु। चिकित्सालये एक टाइमिंग नास्ति, अहोरात्रे तत् अहोरात्रे चलति। चिकित्सालये वैद्यस्य उद्देशः एकम् अपि एकमेव वैद्यस्य उद्देशः रुग्णस्य स्वास्थ्यः बहु उत्तमं भवेत् बहु उत्तमं भवेत् इति
एकैक वैद्यस्य वैद्यस्य उद्देशः अहं चिन्तयामि चिकित्सालये वैद्यस्य वैद्यं चिकित्सालये रुग्णः वैद्य रुग्णः वैद्यात् बहु धनं ददाति परन्तु तत् सम्यक् नास्ति इति अहं चिन्तयामि केन कारणेन जनाः अस्वास्थ यदि जनाः अस्वास्थः भवति तर्हि वैद्यस्य धनम् अधिकं भवति इति सम्यक् नास्ति इति अहं चिन्तयामि अनन्तरं रुग्णः स्वस्थीभूतः भवेत् स्वस्थीभूतः इत्युक्ते तस्य अनारोग्यः भवेत् नाम तस्य स्वास्थ्यं सम्यक् भवेत् स्वस्थीभूतः अनन्तरं वै रुग्णालये भूतः रुग्णालये नूतनानि यन्त्राणि अपि सन्ति वा आम् बहु नूतनानि यन्त्राणि सन्ति तेन किं भवति तेन नाम तस्य रोगनिवारणार्थं सुलभं भवति वा आम् रोगनिवारणार्थं सम्यक् अनन्तरं किमस्ति रुग्णालये अनन्तरं तत्र डेटा अपि अस्ति खलु डेटा थियेटर् अस्ति परन्तु आपरेटिङ्ग् थियेटर् परन्तु अहं संस्कृतशब्दः न जानामि एवं वा अस्तु शल्यक्रियाप्रकोष्ठः अस्ति इति वदतु शल्यागारः इति नास्ति भाण्डागारः इत्युक्ते नाम समूहः इति अस्ति खलु समूहः भाण्डागारः वाहनगारः तत्र शल्यागारः न भवति परञ्च शल्यप्रकोष्ठः शल्यक्रियाप्रकोष्ठः इति वक्तुं शक्नुमः उत्तमम् प्रधान अङ्गं चिकित्सा प्रधान अङ्गं कायचिकित्सा अस्ति कायचिकित्सा स्किन् केर् वा इन्टर्नल् मेडिसिन् जनरल् मेडिसिन् ओ जनरल् मेडिसिन् अस्तु कायचिकित्सा कौमारचिकित्सा अपि अस्ति कौमारचिकित्सा अपि अस्ति परन्तु प्रथम प्रधान अङ्गं कायचिकित्सा अस्ति कायचिकित्सा उत्तमं भवतु महोदय एक सुभाषित एक सुभाषितं चिन्तयामि वैद्यराजा यमराजा सहोदरः यमराजा मृत्युम् एव हरति परन्तु वैद्यराजा धनं च मृत्युं ददाति अग्रे कस्य क्रमः अस्ति अष्टमः मम क्रमः राजश्री महोदय भवती स्वीकृ भवती कुत्र कोलकाता नगरे निवसति वा मम नगरम् इति स्वीकरोतु मम नगरं कोलकाता नगरं मम नगरं नगरस्य नाम कोलकाता कोलकाता बहु पुराणः कोलकाता नगरं बहु पुराणः अस्ति पुराणः अपि नूतनं एव अस्ति पुरातनम् अस्ति नूतनम् अस्ति पुरातनम् अस्ति नूतनम् अपि अस्ति कोलकातानगरे प्रथमः कोलकातानगरे बहूनि पुरातन गृहाणि सन्ति अन्यत् नगरे अहं न दृष्टामि एतत् पुरातन गृहाणि गृहाणि भवनानि अपि अत्र नगरं अत्र वातावरणं बहु उष्णम् अस्ति दशमासस्य पर्यन्तम् उष्णमेव अस्ति तत् तदनन्तरं शीतं भवति द्वे त्रीणि मासं शीतलं भवति शीतं भवति तदा
भ्रमणार्थं बहु सम्यक् अस्ति तत् समये भ्रमणार्थं सम्यक् अस्ति नगरे बहु पुरातन मन्दिराणि तथा आङ्ग्ल इङ्ग्लिश् टैम् आङ्ग्ल समयस्य भवनानि अपि बहूनि सन्ति नगरे अद्यतनकाले अत्र फैक्ट्रीज इत्युक्ते किम् यन्त्रागारं अद्यतनकाले बहूनि यन्त्रागारं यत्र नास्ति अतः यौवन यंगस्टर्स युवकाः युवकाः अन्य अन्य देशे गच्छन्ति यत्र न अत्र न तिष्ठन्ति कोलकाता नगरे अद्यतनकाले सीनियर सिटिजन्स इत्युक्ते वयसीनः ज्येष्ठनागरिकाः बहूनि अस्ति सन्ति अन्य देशस्य अपेक्षया अत्र कॉस्ट ऑफ लिविंग इत्युक्ते कॉस्ट ऑफ लिविंग जीवनयापनस्य जीवनयापनार्थं न्यूनं धनम् अपेक्षितम् किञ्चित् न्यूनं धनम् अपेक्षितम् इति अहं चिन्तयामि किञ्चित् न्यूनम् अस्ति किञ्चित् अन्य नगरस्य अपेक्षया न्यूनम् अस्ति बहु सुन्दरम् अपि अस्ति जनाः बहु अन्यार्थं बहु हेल्प् आत्मार्थ जनाः भवति बहूनि बहु सहकुर्वन्ति सहायं कुर्वन्ति बहु जनानि सर्वे बहु सहायं कुर्वन्ति अत्र अहम् आगत्य पञ्चविंशतिवर्षाः भवति अहं कोलकाता नगरं बहु इच्छामि बहु सुन्दरम् अपि अस्ति भवान् भवन्तः सर्वे अपि अत्र आगच्छन्तु उत्तमम् आगमिष्यामः चिन्ता नास्ति अहमपि कोलकाता नगरे आसम् नाम मम प्रथमा वृत्ति तत्र एव आसीत् कोलकाता नगरे तत्र अहं झौतल्ला परिसरे निवसामि झौतल्ला परिसरे मम कार्यालयः आसीत् लैंड्सडाउन मार्गः अस्ति तत्र मम निवासः आसीत् मम गृहं लैंड्सडाउन मार्ग तः वन कटिंग गल्ली एकः गल्ली समीपे एव अस्ति वा बहु समीपे अस्ति भवन्तः अत्र आगच्छेत् चेत् मम गृहं निश्चयम् आगच्छन्तु निश्चयेन आगमिष्यामि उत्तमं निश्चयेन आगच्छन्तु अहं मम नगरं बहु प्रौड्लि दृष्टयामः उत्तमम् अद्य अपि पञ्च रूप्यकाणि भोजनं प्राप्नुमः शक्नुमः पञ्च रूप्यकाणि न दश रूप्यकाणि माच् बात् इत्युक्ते मीनं मत्स्य ओदनं ओदनं प्राप्तुं शक्यते उत्तमम् उत्तमम् अनन्तरं कस्य क्रमः अस्ति अधुना गीता महोदय भवती स्वीकरोतु संस्कृतव्याकरणम् इति विषयं स्वीकरोतु संस्कृतव्याकरणं तु बहु इण्ट्रेस्टिङ्ग् इत्युक्ते महोदय
बहु इंटरेस्टिंग भवति भवति एव वदतु मम कृते मम कृते मयम् मयम् संस्कृत व्याकरणं रोचते इति वदतु रोचते मम आसक्तिः संस्कृत व्याकरणे बहु अस्ति अस्ति अग्रे संस्कृत संस्कृत व्याकरण संस्कृत व्याकरणं पाणिनः पाणिनः पाणिनि महर्षि पाणिनि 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 महर्षिः संस्कृत भाषायाः व्याकरणकारः उत्तमम् बहुत्तमं पाणिना संस्कृत व्याकरणं रचितं लिखितं रचितं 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 अग्रे अष्टाध्यायी.com मध्ये वयं व्याकरणभाषां सम्यक् पठितुं शक्नुमः अग्रे इदानीं कोऽपि संस्कृत व्याकरण कक्षाः भवति चेत् अहं तस्मिन् कक्षायां मेलितुम् इच्छामि अग्रे के अंशाः सन्ति व्याकरणे संस्कृत व्याकरणे सन्धिः समासः अलङ्कारशास्त्रं च सन्ति संस्कृतव्याकरणं वयं सम्यक् जानामि जानीमः चेत् बहवः संस्कृतश्लोकानाम् अर्थं ज्ञातुं शक्नुमः संस्कृत संस्कृतव्याकरणं बहु बहु विस्तृतः विषयः अस्ति व्याकरणम् इत्युक्ते किं प्रथमः प्रश्नः व्याकरणम् इत्युक्ते किं गीता महोदय सामान्यतः नाम सरलतया शब्दानां शासनम् इति व्याकरणं खलु शब्दानां शासनम् इति व्याकरणं तेन किं भवति व्याकरणपठनेन किं भवति साधुशब्दः असाधुशब्दः पृथक् कर्तुं शक्नुमः अतः व्याकरणं पठनीयम् अतः सर्वैः व्याकरणं पठनीयम् व्याकरणं पठनीयं भाषायाः विषये अपि सम्यक् ज्ञानं प्राप्तुं शक्नुमः व्याकरणपठनेन किं भवति भाषा शुद्धा भवति वा भवति भाषा शुद्धा शुद्धा भवति दोषाः न भवन्ति उत्तमम् उत्तमम् अस्तु अग्रे कस्य क्रमः अस्ति सुकन्या महोदय अस्ति वा महोदय भवती कं विषयं चिनोति भवती आस्ट्रेलिया देश इति विषयं स्वीकृत्य वदतु आस्ट्रेलिया देश वयं सर्वे किमपि न जानीमः आस्ट्रेलिया देशस्य विषये तर्हि आस्ट्रेलिया इति विषयं स्वीकृत्य वद कियत् नाम कियान् कालः अस्ति भवती तत्र अधुना त्रयोदश वर्षात् पूर्वं भवति अस्तु तर्हि अस्तु भवती वदतु अधुना आस्ट्रेलिया देश आस्ट्रेलिया देशः बहु बृहत् अस्ति तत्र बहवः देशतः जनाः अत्र वसन्ति बहवः संस्कृति संस्कृत मल्टिकल्चरल् कथं वदामः
संस्कृतिः संस्कृतयः संस्कृतेः बहवः संस्कृतेः जनाः अत्र अत्र पालयन्ति दे फॉलो डिफरेंट कल्चर्स विंशति प्रतिशत मरुभूमिः अस्ति अत्र तत्र रात्रौ आकाशे बहवः नक्षत्राणि द्रष्टुं शक्नुमः यदा ग्रामस्य समीपे गत्वा तत्र लाइट पोल्यूशन प्रदूषणं नास्ति अतः बहु सम्यक् अस्ति अत्र आकाशे रात्रौ अत्र बहवः देशतः पर्यटकाः अपि आगच्छन्ति अत्र विहारस्थलानि बहवः विहारस्थलानि सन्ति जनाः भिन्नभिन्न भाषया भाषन्ति भाषाभिः भाषन्ति उत्तमं भाषन्ते जनाः भाषन्ते अग्रे अग्रे तत्र विशेषः कः अस्ति आस्ट्रेलिया देशस्य विशेषः कः अत्र आदिवासिनः तेषां संस्कृतिः बहु विशेषसंस्कृतिः अस्ति उत्तमं पर्याप्तम् उत्तमम् आदिवासिनः संस्कृतिः उत्तमा अस्ति उत्तमा अस्ति आदिवासिनः इत्युक्ते एबोरिजिनल्स् इति उच्यते खलु आङ्ग्लभाषा अधुना कः कालः तत्र ग्रीष्मकालः अस्ति वा शैत्यकालः अस्ति आस्ट्रेलिया शैत्यकालः अस्ति महोदय शैत्यकालः इदानीं 9 डिग्री एव अस्ति ओ एवम् उत्तमम् उत्तमम् उक्तवती अग्रे कस्य क्रमस्ति अन्तिम जया महोदय जया महोदय भवती यथा इच्छति तथा वदतु चिन्ता नास्ति एकं विषयं स्वेच्छया वदतु स्व इच्छया वदतु दट् इस् इवन् मोर् डिफिकल्ट् महोदय एकं विषयं चिनोतु भगवद्गीतायां विषये भगवद्गीता इति विषयम् आश्रित्य वदतु भगवद्गीतायां भगवद्गीतायां सप्तशत श्लोकाः सन्ति सप्तशत श्लोकाः सन्ति भगवद्गीता इति what do you say for manual like a life manual जीवन मार्गदर्शक यथा भवती इच्छति वदतु ग्रंथः इति स्वीकरोतु शब्दः ओके भगवद्गीता जीवन मार्गदर्शक ओके मार्गदर्शिता ग्रंथः बहु पंडिताः उक्तवन्तः कुरुक्षेत्रे कृष्णः अर्जुनेन उक्तवान् अहं प्रतिदिनं एकः अध्यायः पठितुम् इच्छामि पठनं करोमि
मम पुत्रौ सह पुत्रौ द्वौ पुत्रौ भगवद्गीता शृणुतः उपनिषत् उपनिषत् समान भगवद्गीता उपनिषत् समानम् इति बहु पण्डिताः उक्तवन्तः उक्तवन्तः उत्तमं पर्याप्तमस्ति महोदय उत्तमं महोदय हा एकं श्लोकं वक्तुम् इच्छामि भगवद्गीतायां विषये हा वदतु भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्च क्रियते तस्य यमेन न चर्चा यमेन न चर्चा सम्यक् भगिनी सम्यक् भगिनी भजगोविन्दं भजगोविन्दं शङ्कराचार्य लिखितवान् गतसप्ताहे रविवासरे शङ्करजयन्ती गतसप्ताहे अभवन् आसीत् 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 महोदय मम भर्ता वदति आस्ट्रेलिया देशस्य विशेषः क्रिकेट् अस्ति क्रिकेट् इति तु सत्यमस्ति भारतदेशस्य न महोदय अत्र तु एनएफएल फुट्बाल् एव फुट्बाल् फुट्बाल् अस्ति वा आम् अत्र क्रिकेट् अधिकं नास्ति महोदय उत्तमम् उत्तमम् अस्तु तर्हि पश्यतु अस्माकं संस्कृतसम्भाषणस्य अभ्यासः कीदृशः भवितुम् अर्हति नाम कीदृशं तत्र अभ्यासस्य आवश्यकता अस्ति इति वयं तु सर्वे जानीमः खलु व्याकरणं जानीमः विधिलिङ्ग् जानीमः कर्मणि जानीमः सर्वं जानीमः परञ्च यदा सर्वं नाम मस्तिष्के तु सर्वम् अस्ति परञ्च यदा मुखे नास्ति चेत् किं तस्य उपयोगः सरलतया वक्तुं वयं शक्नुमः इति अस्माकम् उद्देशः लक्ष्यम् अस्ति सत्यं खलु आम् महोदय समयेन शब्दाः मुखात् बहिः न आगच्छन्ति बहिः न आगच्छन्ति किमर्थं न आगच्छन्ति अभ्यासः नास्ति अभ्यासः नास्ति अवसरः नास्ति अवसरः नास्ति अवसरः नास्ति अतः कष्टकरः अपि नास्ति परिसरः अपि नास्ति वातावरणं नास्ति संस्कृतवातावरणं नास्ति वातावरणं अतः किञ्चित् समयः नाम भाषाप्रवाहिकता प्राप्तुं किञ्चित् समयः आवश्यकः यदा वयं सर्वे मत्तूर् ग्रामे निवसामः चेत् सुलभं भवति एव प्रतिदिनं जलम् आनयतु भोजनं सिद्धम् अस्ति वा बहु बुभुक्षा अस्ति अधुना शीघ्रं जल शीघ्रं भोजनं ददातु इति सर्वं वयम् अनुक्षणं वदामः खलु तेन तु सुलभं अहं तु सर्वदा मत्तूरु ग्रामे निवसितुं चिन्तयामि महोदय यदा अहं सेवानिवृत्तः भविष्यामि तदा अहं मत्तूरु ग्रामे पुनः तत्र नाम मम ग्रामः मत्तूरु ग्रामः अहं तत्र एकं गृहं क्रीत्वा निवसामि अहमपि अवश्यं गच्छामि महोदय यदा कदापि समयः भवति चेत् अहं तत्र एव गच्छामि तत्र एव निवसितुम् इच्छामि उत्तमम् उत्तमम् अस्तु तर्हि अधुना अस्माकं डेलाइट सेविंग कदा पिहितं भविष्यति अधुना प्रचलति वा डेलाइट सेविंग आम् महोदय सो आई वांटेड टू मेक इट फ्रॉम 6 टू 8 बैक कैन वी मेक इट फ्रॉम 6 o'clock टू 8 o'clock इंडियन टाइम I think Indira Mahodaya had difficulty. That's a, only Indira Mahodaya. No, not Indira, Saraswati Mahodaya has a difficulty.
इंदिरा महोदय सास्ति. So can we make it 6:30 to 8:30? When will the daylight saving stop? I mean, when it will, when it November mode. November mase samaptam bhavati. Astu. Astu. Tasmat param kinchi chintayama. Chintanasti. Avat paryantam eva me. Prati saptahe panchadasha nimeshaha bhasha kartum shakyate va. हाँ परंतु पंचदश निमिषान नाम तत्र सर्वेषां कृते अवसरः न लभते खलु. अतः काठिन्यं तत्र किञ्चित् अधिकं. परन्तु एकैकं वाक्यं वक्तुं तु शक्नुमः महोदय. एकैकं वाक्यं वक्तुं शक्नुमः परञ्च एकं विषयं स्वीकृत्य वक्तव्यम् अस्ति चेत् किञ्चित् तत्र चिन्तनमपि भवेत् खलु. नाम नदी, नदी इति विषयं स्वीकरोतु. अनुक्षणं नदी तस्य विषयस्य किमपि अस्ति चेत् वक्तुं शक्नुमः. नाम अपेक्षितम् अस्ति. अधुना रुग्णालयः, रुग्णालयः सा सम्यक् जानाति अतः सा सम्यक् वक्तुं शक्नोति. परञ्च यदा गणितम् इति विषयम् अहं न जानामि गणितं विषयः अस्ति वा नास्ति, गणितम् अस्ति चेत् किञ्चित् काठिन्यम् अनुभवति खलु. परञ्च कथं वक्तव्यं नाम यदा विषयस्य ज्ञानं नास्ति चेत् कथं वक्तव्यम् इति अपि एका कला अस्ति. नाम न जानाति गणितम् अहं न जानामि परञ्च मम गणितस्य अनुभवः यदा अहं विद्यालये आसम तदा गणितं गणिते बहु काठिन्यम् अनुभवम् इति वक्तुं शक्नुमः. नाम सो दैट्स द ट्रिक यू नो. सो इफ यू गेट अ सब्जेक्ट हाउ डू यू हैंडल इट, दैट इज द आइडिया. एंड हाउ डू यू हैंडल इट, सर्वे सर्वे मिलित्वा एकः सब्जेक्ट वदामि. एक एव विषय वन सेंटेंस. ओके अग्रिमे सप्ताह अग्रिमे सप्ताहे कः विषय स्वीकरिष्यति अधुना एव निश्चयं करोतु महोदय. कथा कथा उक्तवन्तः किल एकवारं. हा हा कथा निर्माणे निर्माणं कृतवन्तः. कथा एव कुर्मः महोदय. कथा निर्माणं करिष्यामः. अस्तु उत्तमम्. अस्तु अग्रिमे सप्ताहे करिष्यामः. विषय चिनोति तथैव कथा. कथा न न विषय विषये कथा विषये कथा. अस्तु तर्हि विषय विषय चयनम् अधुना करो कुर्मः वा अग्रिमे सप्ताहे एव कुर्मः. अग्रिमे अग्रिमे सप्ताहे अग्रिमे सप्ताहे प्राइस. अस्तु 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 समापयामः वा. अस्तु शान्ति मन्त्रं कः वदति का वदति प्रिया महोदय भवती वदति वा शान्ति महोदय. जयन्ती राममूर्ति ओ सा निर्गतवती. हा भवती वदतु पूर्णमुदच्यते पूर्णस्य पूर्णमाताय पूर्णमेवावशिष्यते. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् लोका समस्ता सुखिनो भवन्तु. ॐ शान्ति शान्ति शान्तिः. अस्तु मिलामः. शुभदिनं शुभरात्रिः सर्वेभ्यः. धन्यवादः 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 महोदय.